ॐ रौं रं ॐ श्रीं ठं व्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां यूं ॐ रौं रं ॐ श्रीं ठं व्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां यूं ॐ रौं रं ॐ श्रीं ठं व्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां यूं ॐ रौं रं ॐ श्रीं ठं व्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां यूं ॐ रौं रं ॐ
ॐ श्रीं ठं व्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां यूं ॐ रौं रं ॐ श्रीं ठं व्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां यूं ॐ रौं रं ॐ श्रीं ठं व्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां यूं ॐ रौं रं ॐ श्रीं ठं व्रीं पत्रे पत्रे देवानां ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां यूं ॐ रौं रं ॐ श्रीं ठं व्रीं पत्रे
पत्रे पत्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां यूं ॐ रौं रं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां यूं ॐ रौं रं ॐ श्रीं ठं ह्रीं पत्रे पत्रे देवानाम् ॐ भूते द्वीपे ह्रीं सौं गौं त्रीं योगपीवात्मानं रां रं भगवते ग्लां महाष्टयोगसिद्धिं मां प्रदात्रे श्रीसहजानन्दपरमात्मने नमः। ॐ ठं भं ऐं रां यूं ॐ